श्री श्रीमते रामानुजाय नमः श्री देवी देवीसमेत श्री श्रीनिवास सुप्रभातं नमामि पद्मापतिपादपङ्कजं करोमि पद्मापतिभूजनं सता वदामि पद्मापदिनामसुन्दरम् भजामि कल्याणपुरातिपंसत गोविन्दगोपालसुरे सवन्त्याकारिन् भगवन् मुकुन्त श्रीनाथकल्याणपुरातिराज कारुण्यमूर्ते तव सुप्रभातम् सर्वज्ञ सर्वप्रद सर्वशेषयग्रीवपदङ्केतो कंसप्नकल्याणपुरादिराज कल्याणमूर्ते तव सुप्रभातम् समाश्रिता नाम भयप्रदातः सर्वान्तरात्मन् सकलातिनाथ लोके सकल्याणपुरादि वाचिन् अनादिमूर्ते तव सुप्रभातम् चक्रादिरेगाङ्कितपादपद्मा प्रसन्ननारायण देवदेव चैत्यज्ञकल्याण पुरादिराज के विश्वमूर्ते तव सुप्रभातम् विष्णो ऋषि केशविभो मुरारि श्रीकृष्णपद्माक्ष हरे नृसिंहा श्रीरामकल्याणपुरादिराज हे चक्रभाणे तव सुप्रभातम् वैकुण्ड दामोदरविश्वगुप्तः भूमिसनीलाप्रियगड्गबाणे लक्ष्मीसकल्याणपुरादिराज हे भूतनारे तव सुप्रभातम् उपेन्द्रकल्किं कमडस्वरूपा वसुदे वसुनो अनन्तकल्याणपुरादिराज के लोकबन्तो तव सुप्रभातम् स्वर्णनत्यास्तड नित्यवास घोधीसकल्याणपुरादिराजा भन्तो तव सुप्रभातम् प्रमर्षिरोत्रार्षिदपादपद्मा गजेन्द्रमोक्षप्रदशेष सायिन् पद्मे सकल्याण पुरादिरज शेषा त्रिभासिं तव सुप्रभातम् त्रिलोकनाथाच्युदकैडबारे यथोक्तकारिन् कागोस्तकल्याण चन्द्रार्कसक्षुस्तव सुप्रभातम् हे वीरसत्यव्रत पार्थसुधा हे पुण्डरिकाक्षमनोविरमा श्रीकान्तकल्याणपुरादिराज गोदण्डभाणे तव सुप्रभातम् प्रदत्तसामि करतुल्यते जघ हेमाब्जतिभिप्रियसौरिराज मधुग्नकल्याणपुरादिराज सदात्रिवासिं तव सुप्रभातं सीतासमालिङ्गिरसुन्दराङ्ग राम, पुरादिराज हे ताडकारे तव सुप्रभातम् श्रीगण्डनक्षेत्रसमीपवासिन् गोवर्धनोत्तारकनन्दसुना े नादकल्याण पुरादिराज हे तेन भन्दो तव सुप्रभातम् हृपद्ममध्ये कृतनित्यवास दियो राजपुत्रे प्रिय मेघवर्ण के सुरकल्याण पुरादिराज हे स्तम्भसूनो तव सुप्रभातम् शाब्तिमध्ये श्रीधोकदल्पा लक्षं ज्ञा समासेविदपादपद्मा हे देवकल्याणपुरादिराजा गोट्यर् जगान्दि तव सुप्रभातम् पद्मावती रमणमध्यस्य वरागरूपिन् स्वामीन् त्रिविक्रमविभोचितजामदज्ञा श्रीरङ्गनाथममदधास्य हन्तः कल्याणपत्तनवते तव सुप्रभातम् श्रीवेङ्कटेशपुरुषोत्तम सार्गवाणी वक्षस्तकौस्तुभमणि धृतपाञ्ज वैडूर्यरत्नमणि मौक्तिकहारतारिन् कल्याणपत्तनपते तव सुप्रभातम् प्रभुं सम्पुरेशं विनायो न सदा सम्पुरिषं भजामि स्मरामि अरे सम्पुरे स प्रचीद प्रचीद प्रभु संपुरेश प्रयच्छ प्रियं त्वम् एनातिकल्याणपुरेश्वरस्य नामानि भक्तप्रियतायकानि भक्त्या पडन्तस्तकलार्थसिद्धिम् अद्योत्तमं मोक्षपदं भजन्ति इति श्रीपद्मावती देवी समेत श्री श्रीनिवास सुप्रभातं समाप्तम्